चित्रगुप्तापि धर्मराजं वेदितं नासिकाये नाराक्षाय महापारता सदा साक्ष्यं सर्वयथा योग्यं समजागाति धर्मारतम् पापं च शप रक्षति चित्रगुप्ताप्यं सर्वज्ञ शरणागच्छति सर्वणां वामनं पुत्रा सर्वभूपाताचारिणः दूरशरणं विज्ञान दूरदर्शं ततोऽस्यः येषां पत्न्यास्तथा भूता स्वर्णयं तीर्थगाह्य स्त्रीणां विचिष्टे तं सर्वातां विजानन्ति तत्त्वः नरें प्रेक्ष्य प्रत्यक्षं यत् प्रोक्तां च कृते यतं सर्वमावेदयन्तेव चित्रगुप्ताय ते चञ्चता चातास्ते धर्मराजस्य मनुष्याणां शुभाशुभं मनोवाक्यं यमं कर्मं सर्वजानान्ति तत्त्वः एवं तेषां शक्तिरस्ते नृत्यां नृत्याधिकारिणां कथयन्ति निर्मणा कर्मं शरणां सत्यवादिता भक्तदाने च सयोक्ताय सतोष्यत्यं त्रायणा भवन्ति कश्चित् सौम्याय स्वर्गमोक्षप्रदायिनिः पापिनां पापकर्माणि ज्ञात्वां ते शतवादिनः धर्मराजा पुरं प्रोक्ताय जानयति दुःखदायिनः आदित्यचन्द्रबिलो नल च धौर्मभूराभो हृदयम्य च अहच्चं रात्रिचौभे च सन्धे धर्म च जानाति नरस्य वर्तम् धर्मराजा चित्रगुप्तः शरणां भास्करादय कायास्तं तत्र पश्यन्ति पापां पुण्यं च सर्वशः एवं सुनिश्चितं कृत्वा पापिनां पातकं यमः आह्यं प्रानिजं रूपं दर्शयन्ति भीषणं पापापिष्टास्ते परच्छन्ति यमरूपं भयङ्करं दण्डहस्तं महाकायं महिषापरिसंस्थितं पल्लयां भूदानि दोष्यं भजनाचरानि भवं भूतत्वां प्रभादधे भीमं त्रासां सुदशयोत्तमं योजनात्रं विस्तारं वापि तुल्यं विलोचनं इष्टकरालभं वन्द्यं रक्ताक्षं निर्धनासिकं नित्ये ज्वरादिभूयुक्ता चित्रगुप्तापि भीषणः सर्वदूतां च गर्जयन्ति यमतुल्यास्तदेतके तमदिष्टां भयभीतेस्तु हा हेति वदतले यलः खलः अदतानं पापात्मां सम्पते कृदन्ते पुनं ततो वदन्ति न सर्वात् कर्मान्धाक्षं पापिनः शोचतं स्वानिनं कर्माणि चित्रगुप्ताय मायज्ञा भो भो पापदुचा दुराचार अहंकार प्रदोषिता किमार्थं मजितं पापं युष्माभिरविवेकभिः काम क्रोधाद पुंताय संगमने च पापिनां तत्पापं दुःखदं मूढा किमार्थं चरितं जनाः किर्वन्तं पुरायुभं पापान्तः तथासितः तथैव यातना भोग्याः किमिदान्तिं परं मुखा तीर्थान्ते यानि पापानि युष्माभ्यं शुभयते तानि पापानि दुःखस्य कारणं न च भक्षणां मूर्खे अवत पंडिते वापि दरिद्रं वा शरणाविते सबले निर्मले वापि समर्विते यमः स्मृतः चित्रगुप्तस्य ते वाक्यं श्रुत्वा ते पापिनस्तदा शोचन्तः स्वानिनं कर्माणि भीषणं तिष्ठति निश्चलाः धर्मराजापि तिष्ठन्त्वा चोरवाना च
लास्थितां याज्ञापयन्ति पापानां सारिष्टचैव यथोचिताम् ततस्ते निर्दया दूता तस्तादितं वन्दितः गच्छ पापे महाघोरा नरकालातिभीक्षणां यमयाज्ञाकारिणो दूता प्रचण्डचण्डकादय एकपाशेन तबन्धवा नयन्ति नरकापते तत्र भिक्षो महानेको जलधा गिरसम्प्रभा पञ्चयोनं विष्टेभिस्त्रीण एकयोजनमूर्छितः तदभिक्षे शिखबन्धत्वा धोमुखं ताडयन्ति ते रुदन्ते ज्वालिता तित्रे तेषा त्रात न विद्यते तस्माभ्यं सालमे भिक्षे लम्बते न कपानिना पापिनः द्वे पासा परे सन्ता यमदूतस्य ताडिताम् क्षयमाध्यं वो अपराधं ते कीर्ता जलपुटा इति विज्ञापयन्ति दातुता प्राश्चास्ते निराशया पुनः पुनश्च तत्ते दूते हर्यन्तः लोहस्तभे मुदाग्रस्ततो मेनं कुन्ते गर्दाभिसले विषम् ताडना चैव निचेष्टा मूर्छिता ये च भवन्ति ते तथा चेतिष्ठा निष्ट्वा क्रीडास्ते वदते हि भो भो पापं दुराचारं किमर्थं दुष्टचेष्टतमं शुभानि च ददानि जालान्याप्यम् अवचितमं ग्रासाभ्रमपि ततो तो नोदन्ताना सर्वाय स्वयो बलिं नमस्कृता नातिथियो न कीर्तं पितृतर्पणं यमस्यं चित्रगुप्तस्य कीर्तेन्द्वानामोर्मं न जप्तं च तयो मृतं न भवते यातनां नापि कीर्तनकृतं तीर्थे पूजितां नैवं देवता ग्रहासं स्थितेनापि हन्तकारापिं क्रोधिता स्वोत्तिष्ठायतन सोन्तं मोक्षव फला पापफलं स्वयं यतस्यं धर्महीनास्यं तदश्रितादशं बीजमं क्षेमापराधं कुर्येते भगवानं हरिहरेश्वरः वयं तु सपराधानं दण्डादं विददायज्ञां यमुक्तां तते दूतां जदेतायन्ति तान्मां नलङ्गां सर्वेष्टाय प्रतिपातास्ताञ्जनाद्यः पत्नानास्यं परत्ते च गाया गात्रं छेदो भवेत् तथा नाधनहं पतितानां स्वावानो भक्षायन्ति रुदन्ति ते रुदन्तश्च ते ततो दूते मूर्खपाय प्रोढेणुभिः निबध्यायहं विवेद्यः पाश्चाह्यन्तं क्रमे मूतग्रयः पापिनां केपं विधयन्ते ककच्यं काष्ठपदे विदा क्षेपित्वां चार्यते धरापस्ते ऊठार्यं खण्डादशकृता अर्घखट्कावतं केचा दैत्यं मूर्धनिशायिकम् अपरं यन्त्रमध्यस्था पीडयन्ति चतुष्दण्डवतं केचितं परज्वलामानास्तु सांगारं परितो वीक्षं कूलमुखं वशस्त्वाया च धात्मायन्ते लोडपीडवतं केदितामयं पाके तेलपाक्यं तथा परे कठाक्षं वतावत्यं परक्षन्ते यतस्ततः किरचं गजेन्द्राणां क्षिप्रयन्ते पुरतं पथे बन्धवा हस्तो च पादो च क्रियन्ति क्रियादो मुखा क्षिप्रयन्ते केपकूपेषु प्रायन्ते केऽपि पर्वतां निगमनाः किर्माकुण्डेषु दूयन्ते किर्मभ्यः परे वज्रतुण्डं महाका करगिद्धां रामसे गृध्भ्यः शरकुशान्तं श्रोदेशे निद्रां वायसे च चतुर्भिः
चतुर्भिः ऋणं व्यं प्रणायन्ते देहि सर्वधनं पदं यमलोके मया दृष्टो धनं मे भक्षितं त्वया एवं विवदमानायां पापिनां नरकालये चित्पां सदसं दूतां मासखण्डा दन्दन्ति च एवं सदा ताडयन्ता दूता संस्कृतं यमशासनात्मम् तानि शास्त्रदिशं घोरेषु क्षिप्रयन्ति नरकेषु च नरकां दुःखबहुलात्येते वीक्षसमेततहं तुष्टायं यमीमहं दुःखं त्वागचामा यगोचरं ततो रक्ष्यान्ति लाक्षेणि नरके सन्ति केचरः तेषामध्यं घोरतामां घोरेतां वेगवंशते तमीक्षं लोहं संकोष्ठेव महारौरववंशामलि रौरवहं कुलमङ्गलः कालसूत्रं पुतिमृत्तिकः सदधातं लोहितादस्यं सविशं शतप्रतापनः महानिरकाकुलां सजिनं महापतो अविचीरातिनामिष्टं कुम्भिपाकास्तथैव च संतपा परतापनं नामी नरस्तेपनस्तोत वेकवेशतिः नानापीडा मया सर्वे नानाभेदा परकल्पिता नानापाकविपाक्य च किन्नरो धीराधिष्ठिता एतेषु पतिता मूढा पापिष्टा धर्मवर्जिता तत्र मोजन्ति कल्पयन्ते हस्ता नरकयातनां यस्तां विष्णुधनातेवं विष्णुरौरवबाधे च यातना मुक्ते नरो वा नारी वा मिथं सकलं निर्मिताम् एव कुटुम्बभ्यं वीराणाम् उदरभयम् एव वा विसर्जयो भयं प्रेते भुक्ते तात फलमीदृशम् एकः पर्वते धायां हि वन्देश्वर कलेश्वरं कुशलेत परार्थेयो भूतदोषं यदभृतं देवनाशादितं तस्मै यमाने निरय पुनं भुक्ते कुटुम्बपोषस्यं हतदिव्यम् इवातुरः केवलं हा धर्मेण कुटुम्बं भरणसुखाः येति जीवं धनामिष्टं चरमतमसां पदम् अगस्त्रायस्य लोकस्य यावच्चायतनादेय कर्मशये समो न कर्म्यं पुनात्रं वर्जसोचः इति श्री गरुड़ पुराणे सौरभद्वारे यम यात्रा निरूपण नाम तृतीयोऽध्यायः अनादिनो धनो देव शंखचक्र गदाधर अव्यय पुंडरीकाक्ष पेत मुक्ति पदो भवः। अब चाहिँ हिजो पहिलो अध्यायमा मान्छे मरिसकेपछि के गर्दा कसरी शरीर उत्पत्ति हुन्छ अनि कतिवटा 16 वटा शहरको नाम बताएको थियो। अब त्यो 16 नाम शहरमा के कर्म र के भोग गर्दछ भनेर दोस्रो अध्यायमा वर्णन गरिएको छ। फेरि गरुडजी आज्ञा गर्नुहुन्छ कि कसलाई भनेपछि भगवानलाई सोध्नुहुन्छ कि हे भगवान यमलोक जाने बाटो कस्तो छ, दुःखदायी छ, पापीहरू कसरी जान्छन्, आज्ञा होस् भनेर भन्दाखेरि श्री भगवान आज्ञा गर्नुहुन्छ कि हे गरुड सुन, यमलोक जाने मार्ग कहन्छु, यो बाटो अति दुखदायक छ, एकदम दुःखदायी छ, तर तिमी मेरा भक्त हौ, त्यो बाटोको दुख सुन्दैमा तिमी अन्त्यत्य गराउनेछौ। त्यो बाटो सुन्दैमा यति जल लाग्दछ भने त्यहाँ जाँदाखेरि भोग्दाखेरि कस्तो हुन्छ भन्ने कुरा छोडिदिनुहोस्। अब सुन्नुहोस्, त्यो कस्तो छ भने त्यहाँ विश्राम गर्ने